नपाठा बेचिस ओव्याम् नमोजी शिवा अपरिमिता आदि अनादि मायातीता ब्रह्मानंदा शाश्वता ज्योतिर्मय स्वरूपा पुराण पुरुषा अनादिसिद्धा आनन्दवनविलासा मायाचक्रचालका अविनाशा अनन्तवेषा जगत्पते जय जय विरूपाक्षा पञ्चवदना कर्माध्यक्षा शुद्धचैतन्या मनोजदमना मनमोहना कर्ममोचका विश्वम्भरा जेते सर्वदा शिवस्मरणा ते थे भुक्तिमुक्त्यानन्दकल्याण नानासङ्कटे विघ्ने दारुणा न बाधति कालत्रयी संकेते अथवा हास्य करुणा भलत्या मिषे घडो शिवस्मरण न कळता परिसलोहालागुना झगडता करीतसे न प्राशिता अमृता अमरकाया होत यथार्थ औषधनीणता भक्षित परिरोग हरे तत्काळ जय जय मङ्गलधामा निज जन तारक आत्मा रामा चराचर कल्पद्रुमा नामा अनामा अतीता हिमाचलसुता मनरञ्जना स्कन्दजनकाशपरि ध्वजदहना ब्रह्मानन्दा भाललोचना भवभञ्जना महेश्वरा हे शिवा वामदेवा अघोरा तत्पुरुषा ईशाना ईश्वरा अर्धनारीनटेश्वरा गिरिजारङ्गा गिरिशा धरा मानस सरोवरी तु शुद्धमराळ क्रीडसि निर्धारी तवा पारगुणांसि परोपरि सर्वदा वर्णिति आम्नाय नकळे आपणची सर्वकर्ता कारण कोटे प्रकटसियाचन अनुमान न पडे ब्रह्मादिका णो नि भक्ता मानस तेथे चि प्रकटसी जगन्निवास स्वांगे उडी उडीखलि सदा शिवही अक्षरे चारी सदा उच्चारी जाची वैखरी तो परम पावन संसारी, नि तारी इतराते। बहुतशास्त्रभक्ते नर प्रायश्चित्तान्से करिती विचार परिशिवनाम एकपवित्र सर्वप्रायश्चित्ता आगणे नामाचा महिमा अद्भुत त्यावरी प्रदोषव्रत आचरत त्यासि सर्वसिद्धिप्राप्त होत सत्य त्रिवाचा. जय जयाजीपञ्चवदना महापापद्रुमनिकृन्तना मदमत्सरकाननदहना निरञ्जना भवहारका हिमाद्रिजा माता गङ्गाधरा सुहास्यवदना कर्पूरगौरा पद्मनाभमनरञ्जना त्रिनेत्रा त्रिदोषशमना त्रिभुवनेशा नीलग्रीवा अहिभूषणा नन्दीवहना अन्धकमर्दना दक्षप्रजापतिमखभञ्जना दानवदमना दयानिधे जय जय किशोरचन्द्रशेखरा उर्वीधरेन्द्र नन्दिनीवरा त्रिपुरमदना कैलासविहारा लीला लीलाविचित्र कोटिभानुतेजा अपरिमिता विश्वव्यापका विश्वनाथा समाधिप्रिया भूतादिनाथा मूर्ता मूर्ता त्रयीमूर्ते परमानन्दा परमपवित्रा परात्परा पञ्चदशनेत्रा पशुपते पयफेन गात्रा परमङ्गला परब्रह्मा जय श्री ब्रह्मानन्दमूर्ति चक्रवर्ती शिवयोगी रूपे भद्रायुप्रती अगाधनीति कथिली स जय जय भस्मोद्धूलिताङ्गा योगिध्येया भक्तभवभङ्गा सकल आराध्यलिङ्गा नीयी वेगी तुजपाशी जेथे शिवाचे नामा, तो धिक् ग्रामधिक् आश्रम धिक् गृह पुर उत्तम धिक्कार, जेथे तेथे कैचा जन्म संसार, ज्यासी शिवशिवछन्द निरंतर, त्याही जिंकले कलिकाला जयाची शिवनामी भक्ति तयाची पापे जळती आणि चुके पुनरावृत्ति तो केवल शिवरूप जैसे प्राणियांचे चित्त विषयी गुन्ते अहोरात तैसे शिवनामी जरी लगत तरी मग बंधन कैचे कामगजविदारकपञ्चानना क्रोधजलद प्रभञ्जना लोभान्धकारचण्डकिरणा धर्मवर्धना दशभुजा मत्सरविपिनकुशाला दम्भनगभेदकासहस्रनयना शोषणा, अगत्स्य महामुनिवर्या आनन्दकैलासविहारा निगमागमवन्द्या दीनोद्धारा रुण्डमालाङ्कितशरीरा ब्रह्मानन्दादयानिधे धन्य धन्यतेचीजन जे शिवभजनीपरायण सदाशिवलीलामृतपठन किं वा श्रवणकरिति पै सूतसाङ्गे प्रति जे भस्मरुद्राक्षधारण करिति त्याञ्चा पुण्यासि नहि गणति त्रिजगति धन्यते जे करिति रुद्राक्षधारण त्यासि वन्दिति शक्रद्रुहिण केवलतयांसे घेता दर्शन तरति जनतत्काळ ब्राह्मणदिचारवर्ण ब्रह्मचर्यादि आश्रमी सम्पूर्ण स्त्रीबालवृद्ध आनीतरुणा या हि शिवकीर्तन करावे शिवकीर्तननावडे अनुमात्र ते जाणावे अपवित्र नाना नानावस्त्रालङ्कार तरी ते प्रेतची जरी भक्षिति मिष्टान्न तरिते ते केवल समान मयुराङ्गी व्यर्थ व्यर्थनयन तैसे नेत्रतया मूलन राहे पापाचे ऐसे निगमागम निगमागमवर्णिति जो जगदात्मा सदाशिवा जासि वन्दिति कमलोद्भव गजास्य इंद्र माधवा आणि नारदादियोगीन्द्र तो ब्रह्मानन्द, शुद्ध चैतन्य अपर्णार्हृदयाब्जमिलिन्द शुद्धचैतन्यजगदादिकन्द विश्वम्भरदयाब्धि जो पञ्चमुखपञ्चदशनयना भार्गव वरद भक्त जीवना अघोर भस्मासुर मर्दना भेदाति भूतपति तो तु स्वजनभद्रकारका संकटी रक्षिसि भोले भाविका ऐसी कीर्ति अलोलिका गाजत से ब्रह्मांडी भनो निभावे तु जलागुना शरणरिघालो अे मी दीना तर्हि या संकटातु न काढुनी पूर्णसंरक्षी